कस्तूरी तिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितां कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् कस्तूरी तिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितां कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् कस्तूरी तिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितां कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् कस्तूरी तिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितां कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् कस्तूरी तिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितां कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् कस्तूरी तिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितां कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् कस्तूरी तिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितां कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् कस्तूरी तिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितां कण्ठे च मुक्ता
परिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् कस्तूरीतिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् कस्तूरीतिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् कस्तूरीतिलकमललाटपटले वक्षस्थले कौस्तुभम् नसागरे वरमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं शूलरितं कण्ठे च मुक्तावली गोपस्त्रीपरिवेष्टितो विजयते गोपालचूडामणि मुखं करोति वाचालम् पङ्गुमलङ्घ्यते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्।